ॐ बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु। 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 ॐ
बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्ये लीं ह्रीं क्लीं शत्रुनाशं कुरु।
ॐ बगलामुखि देव्यै लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्यै लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्यै लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्यै लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्यै लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्यै लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्यै लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ बगलामुखि देव्यै लीं ह्रीं क्लीं शत्रुनाशं कुरु। ॐ